श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 47 सर्गः। प्रतिप्रविष्टे लङ्कां तु कृतार्थे रावणात्मजे राघवं परिवार्यार्ताः ररक्षुर्वानरर्षभाः। हनूमान् अंगदो नीलः सुषेणः कुमुदो नलः गजो गवाक्षो गवयः शरभो गन्धमादनः। जाम्बवान् वृषभः स्कन्धः रम्भः शतवलिः पृथुः व्यूढानीकाश्च यत्ताश्च द्रुमान् आदाय सर्वतः। वीक्षमाणा दिशः सर्वाः तिर्यगूर्ध्वं च वानराः तृणेष्वपि च चेष्टत्सु राक्षसा इति मेनिरे। रावणश्चापि संहृष्टः विसृज्येन्द्रजितं सुतम् आजुहाव ततः सीतारक्षिणी राक्षसीस्तदा। राक्षस्यः त्रिजटा चैव शासनात् समुपस्थिताः ताः उवाच ततो हृष्टः राक्षसी राक्षसाधिपः। हताविन्द्रजिताख्यातवैदेह्या रामलक्ष्मणौ पुष्पकं च समारोप्य दर्शयध्वं हतौ रणे। यदाश्रयादवष्टब्धा नेयं माम् उपतिष्ठति सोऽस्या भर्ता सह भ्रात्रा निरस्तो रणमूर्धनि। निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली मामुपस्थास्यते सीता सर्वाभरणभूषिता। अद्य कालवशं प्राप्तं रणे रामं सलक्ष्मणम् अवेक्ष्य विनिवृत्ताशा चान्यां गतिमपश्यति। निरपेक्षा विशालाक्षी मामुपस्थास्यते स्वयं तस्य तद्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्तास्तथेत्युक्त्वा जग्मुर्वै यत्र पुष्पकम्। ततः पुष्पकमादाय राक्षस्यो रावणाग्नया अशोकवनिकास्थां तां मैथिलीं समुपानयन्। तामादाय तु राक्षस्यः भर्तृशोकपराजितां सीताम् आरोपयामासुः विमानं पुष्पकं तदा। ततः पुष्पकमारोप्य सीतां त्रिजटया सह जग्मुः दर्शयितुं तस्यै राक्षस्यो रामलक्ष्मणौ। रावणो कारयल्लङ्कां पताकाध्वजमालिनीं प्राघोषयत हृष्टश्च लङ्कायां राक्षसेश्वरः। राघवो लक्ष्मणश्चैव हताविन्द्रजितारणे विमानेनापि सीता तु गत्वा त्रिजटया सह ददर्श वानराणां तु सर्वं सैन्यं निपातितम्।
प्रहृष्टमनसश्चापि ददर्श पिसिताशनान् वानरांश्चापि दुःखार्तान् रामलक्ष्मणपार्श्वतः ततः सीता ददर्शोभौ शयानौ शरतल्पयोः लक्ष्मणं चापि रामं च विसङ्नौ शरपीडितौ विध्वस्तकवचौ वीरौ विप्रविद्धशरासनौ सायकैश्छिन्नसर्वाङ्गौ शरस्तम्भमयौ क्षितौ तौ दृष्ट्वा भ्रातरौ तत्र वीरौ सा पुरुषर्षभौ शयानौ पुण्डरीकाक्षौ कुमाराविव पावकी शरतल्पगतौ वीरौ तथा भूतौ नरर्षभौ दुःखार्ता सुभृशं सीता सुचिरं विललापः भर्तारम् अनवद्याङ्गी लक्ष्मणं चासिते क्षणा प्रेक्ष्य पांसुषु वेष्टन्तौ रुरोदजनकात्मजा सा बाष्पशोकाभिहता समीक्ष्य तौ भ्रातरौ देवसमप्रभावौ वितर्कयन्ती निधनं तयोः सा दुःखान्विता वाक्यमिदं जगाद इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 47 सर्गः।